आगमार्थं देवानांगमनार्थं दुरक्षदाम् गुरुघण्टारं तत्रेवना मानराजनम् ये भूता भूषणमुच्चताः ये भूता विघ्नकर्तारस्तेनस्यं दुशिवाग्नया ॐ तुष्टित्यस्मजातवेदो भग्नं निरुतं नमः ज्योतिष्मदीं द्वाधारयामि ज्योतिष्कृतं द्वाधारयामि ज्योतिर्विदं द्वाधारयामि भास्वतीं द्वाधारयामि ज्वलन्तीं द्वाधारयामि वल्मला भवन्तीं द्वाधारयामि दीप्यमानां द्वाधारयामि रोचमानां द्वाधारयामि निरश्रां द्वाधारयामि बृहज्योतिषं द्वाधारयामि बोधयन्तीं द्वाधारयामि जागृतीं द्वाधारयामि घृतं निमिक्षरे घृतमस्य योनिर्घृते श्रुतो घृतमस्वधाम अग्निना अग्निसमिध्यते हव्यमाजुह्वास्यः दीपं ज्योति परं ब्रह्म दीपं ज्योतितमो भः दीपराजाय नमः सर्वोपचारपूजार्थे पुष्पाक्षतां समर्पयामि अतनीते पुनरस्मादक्षप्रप्राणभेनो देवगो अमृतं वै प्राण अमृतमापः प्राणादेव इधास्थानमपक्वजते तावत्त्वं नाति एकदा ब्रह्मण उपहरति श्रीमहागणाधिपतये नमः आनन्दयुर्पुरनिराजनं दर्शयामि निर्कलगद्दुकोनि अना नमः पार्वतीपतये हर हर महादेव हर मंत्रपुष्पं वाणिशंकर स्वामिने नमः ओम आगमार्थं देवानांगमनार्थं रक्षदामो गुरुघण्टारमन्त्रदेवता मानलाञ्जनमो अवदर्पं ये भूता भुविदमुत्सदाः ये भूता विघ्नकर्तारस्तेनस्यं दुशिवाग्नया भू भुवः भूर्भुवः चण्डीश्वराय नमः निर्माल्यं सृत्या ततो दक्षिणमानसस्थकलशोदकं नो कलशस्य मुखे विष्णुकण्ठे रुद्रसमाधृतः मूले रुद्रस्थो ब्रह्मा देवा त्रिगुणाकृताः कुक्षोदगायः सर्वे सप्तद्वीपासुन्दरः अर्वेदो धैर्यवेदो सामवेदो हिरण्यः अंगेदो धैर्यास्त्रवे कलशामुद्राकृताः ओम आकलशेष्ठावति पवित्रे परिच्छदे उत्थे विघ्नेर्वर्तते आपो वायुर्वदनं विश्वाभूतान्यावप्राणाः आपपदव आपो नमापूर्णमाप स्वराडापो विरामावस्वराडावस्यनादुष्याभूतो आपो भूर्भुवस्वराप ओम गंगे चैमने कृष्णे गोदावरी सरस्वती नर्मदे गंगा कावेरी गंगाभद्राणि कृष्णवेणी गोदावरी भागीरथी विख्याता पंचगंगा प्रियतनाः आयां दो देवपदार्थं मम दुर्दक्षयकारकाः क्रसोदकिन पूजाद्रव्यान् प्रोक्ष्या देवं प्रोक्ष्या आत्मानं प्रोक्ष्या तदंग स्थापन मुद्रां दर्शयित्वा इट्ला पट्टुकोनि ओम त्रयम्बकं विदामहे गन्धं विष्णुवर्धनो उर्वारुकं मन्थनान् मृत्योर्मुक्षीयमामृतात् स्थापन मुद्रां दर्शयित्वा सद्यो जातं प्रपद्यामि त्यावाहन दद्यादो सत्यो जाताय मे नमो नमः आसनो समर्पयामि भवे भवे नैति पाद्यं समर्पयामि भवे भवे नेति पाद्यं समर्पयामि अति भवे भवस्तवा इत्यभ्यं समर्पयामि भवोद्भवाय नमः इत्याचमनीयं समर्पयामि वामदेवाय नमः स्नानं समर्पयामि ज्येष्ठाय नमः वस्त्रं समर्पयामि श्रेष्ठाय नमः उपवीतं समर्पयामि रुद्राय नमः आभरणं समर्पयामि कालाय नमः गन्धं समर्पयामि फलविकरणाय नमः धवलाक्षदां समर्पयामि बलविकरणाय नमः पुष्पं समर्पयामि बलाय नमः धूमाघरापयामि बलाय नमः धूमाघरापयामि बलप्रवधनाय नमः दीपं दर्शयामि सर्वभूतदमनाय नमः ఒక్క చుక్క నీరు వదిలిపెట్టేసేయండి నైవేద్యం ఓం భోర్భవస్వ కొంచెంగా నీరు చల్లిన విజయమిటను ఓం భోర్భవస్వ భక్తోదవిషదమిహి ధియో జనః ప్రచోదయాత్ సత్యం వర్తేన పరిణామి అమృతమస్తమృతోవత్నమది సాంగద పరివారమిత భవాని శంకర స్వామినే మహా నారింజ ఫలం నివేదయామి ఓం ప్రణాయ స్వాహ సమానాయ స్వాహ దేవతే పారియం సమర్పయామి ఉత్తరాభిధనం సమర్పయామి హస్తోక్షలయామి పాదోక్షలయుద్ధాజమనియం సమర్పయామి మనోన్మనాయ నమః तांबूलं समर्पयामि तांबूलं दाकंडि तांबूलं समर्पयामि नीराजनं दर्शयामि ओम घोरेभ्यो घोरेभ्यः सर्वेभ्यः आनन्दपूर्णिराजनं दर्शयामि
कलकतिकोण्ठरा नमः पार्वतीपतये हर हर महादेव हर ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् सुवर्णदिव्य मन्त्रोष्पाञ्जलिं समर्पयामि ईशान सर्व विद्यानां ईश्वर आत्म प्रदक्षिण नमस्कारां समर्पयामि भवाय देवाय नमः शर्वाय देवाय नमः ईशानाय देवाय नमः वसुदेव देवाय नमः राज देवाय नमः उग्राय देवाय नमः भीमाय देवाय नमः हते देवाय नमः भवस्य देवस्य पत्ने नमः शर्वस्य देवस्य पत्ने नमः ईशानस्य देवस्य पत्ने नमः पुत्रस्य देवस्य पत्ने नमः उग्रस्य देवस्य पत्ने नमः भीमस्य देवस्य पत्ने नमः देवस्य पत्ने नमः అవి అలా పట్టుకొని ఉద్ధరేనతోని నీరు వేసుకుంటే అక్కడ తర్పణలాగా చూస్తున్నాండి భవం దేవంతర్పయామి శర్వం దేవంతర్పయామి ఈశానం దేవంతర్పయామి వసుదేవం దేవంతర్పయామి రుద్రం దేవంతర్పయామి ఉగ్రం దేవంతర్పయామి భీమం దేవంతర్పయామి మహాంతం దేవంతర్పయామి భవస్య దేవస్య పత్నే తర్పయామి సర్వస్య దేవస్య పత్నే తర్పయామి ఈశానస్య దేవస్య పత్నే తర్పయామి వసుదేవ్ దేవస్య పత్నే తర్పయామి రుద్రస్య దేవస్య పత్నే తర్పయామి ఉగ్రస్య దేవస్య పత్నే తర్పయామి భీమస్య దేవస్య పత్నే తర్పయామి మహతో దేవస్య పత్నే తర్పయామి తర్పయామి తర్పయిత్వా తత్పురుషాయేతి रुद्र गायत्री जपेतु तत्पुरुषाय महादेवाय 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 तन्नो रुद्र प्रचोदयात् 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 अनेन रुद्र गायत्री जपेन भगवान् सर्वात्मघातमन्त्री भवानी शंकर स्वामी देवतार्पणमस्तु वैसाधना सत्पुषामधना सर्करे नेक्षरसेन गन्धातो यन नारिकेलतो यनः आन्द्ररसोदकेन बाधपञ्चामृतस्नानं ओम नो कुच्चंगपिन् आप्याज स्वतमेतते विस्वरस्वमर्ष्णयं खमाभाजस्य संगधे आप्याज स्वतमेतते विस्वरस्वमर्ष्णयं खमाभाजस्य संगधे ओम सत्यो जातं प्रपद्यामि सत्यो जाताय वै नमो नमः भवे भवे नाति भवे भवस्वभां भवोद्भवाय नमः विक्षीरेण स्नपयामि उद्धरेण तो कासे नीरु वेंदी ओम आपोहिष्ठाम यो भवस्नानपूर्तिसाधनां हेरणाय चक्षुदे यो वश्यवतमोरधस्य भाजयादेन हांशदेन वरनाथ स्मारकं नवोय शिक्षयाजमधा आपो नमेधाजनाथ धोतकेन स्नपयामि तदैक्रामणो कारशो विष्णोरस्वस्य भाजः सुरभिनोमुखाग्रत्रन आयोगं शिनारजतो रामदेवाय नमो श्रेष्ठाय नमः श्रेष्ठाय नमः रुद्राय नमः कालाय नमः कलवगरणाय नमः बलवगरणाय नमः बलप्रमथनाय नमः सर्वभूतबलाय नमः स्नपयामि आपोहिष्ठां यो भवस्नानपूर्तिसाधना महेरणाय चक्षुदे योषणवरसस्वभागदेवनः वसदेव मातरः स्मारकं शिक्षयाजमधा आपो नमेधाजनः धोतकेन स्नपयामि ओम शुक्रमसिज्योतिरसि तेजोसि देवो वस्वदोत्मनात् तच्छिद्रेण पवित्रेण वद सूर्यस्य अष्टभिः दधेभ्यो आद्येन स्नपयामि ओम मधुवादारणाय देव मधुच्छरन्ति सिन्धवः माध्वेर्न संस्थानपूर्तिसाधना महेरणाय चक्षुदे यो वश्यवतमोरधस्य भाजयादेनः उषदेन ममातः स्मारकं सखयाय नमः अबोधनगधादनः ओम मधुवादारणाय देव मधुच्छरन्ति सिन्धवः माध्वेर्न संतोषे मधुनक्कमदागतमधोत्पार्थवकारः मधुरस्तरपिता मधुमागमस्तदुर्यः माध्वेर्गावभवन्तनः स्नपयामि ओम तत्पुरुषाय महादेवाय तन्नो रुद्र प्रचोदयात् ओम आपोहिष्ठां यो भवस्नानपूर्तिसाधना महेरणाय चक्षुदे यो वश्यवतमोरधस्य भाजयादेन हांशदेन मातरः स्मारकं नमो यस्य क्षयाजमधा आपो धनगधादनः धोतकेन स्नपयामि स्वादुः पवस्वदव्याय नमने स्वादुनिन्द्राय भवीद्नाम्ने स्वादुरुद्राय वरुणाय वायुदेव भद्रदेव मधुमन्मराभ्यः ईशान सर्वविद्यानाम् ईश्वर सर्वभूतानां ब्रह्मादेव ब्रह्मणो ब्रह्मा शिवो मे अस्पृशदा शिवो शर्करया स्नपयामि आपोहिष्ठां यो भवस्नान
स्नानपूर्तिरसाधन महेरणाय दक्षिणे योगशिववर्धतस्य भादेनः गदेरो वाल्धः यस्य क्षयाय जन्मः आपो जनयधाजनः बोधकेन स्मयामि ओम नो याः पुनर्याफलापुष्प यास्तपुष्परेः बृहत्प्रदोदास्तारं चन्द्रोहरः फलोदकेन स्नपयामि फलोदकेन स्नपयामि ओम नाभविष्ठां योभवस्तानमूर्तिर्धारणः महेरणाय दक्षिणे योगशिववर्धतस्य भादेनः गदेरो वाल्धः यस्य क्षयाय जन्मः आपो जनयधाजनः अस्य श्रीरुद्रस्य प्रश्नस्य अनुष्ठुप्छन्दः अघोर ऋषिः शङ्करजनमूर्तिस्वरूपो योऽसावादिभ्यः परमपुरुषयस्वकेशरुद्रो देवता अग्निकृतधर्मायामिष्टकायागं शतरुद्रये तमाभिदेके विनियोगः सकलस्य श्रीरुद्राध्यायस्य श्रीरुद्रो देवता एका गायत्रीनन्दः विस्रो विष्णुभः विस्त्रः पङ्कजः सप्ताविष्णुभोद्वेदगतो परमेश्वरऋषिः श्रीसाम्बजनादो प्रीत्यर्थे श्रीभवानी शङ्करस्वामी देवता प्रीत्यर्थे सकृतुरुद्रवाराभिदेके विनियोगः नमः शम्भवेदा अग्निहोत्रात्ने अंगुष्ठाभ्यामः अयो भवेज दरसपूर्णमादत्ने तर्जनेभ्यामः नमः शङ्कराय चातुर्मास्यात्ने भ्यामाभ्यामः वयस्कराय विरूढपदमुद्धात्मने अनामिकाभ्यामः नमः शिवाय ज्योतिष्ठोमात्ने कनिष्ठकाभ्यामः शिवतराय सर्वकर्मात्मने करतलकरमुष्ठाभ्यामः नमः शम्भवेद अग्निहोत्रात्ने हृदयाजमः अयो भवेज दरसपूर्णमादत्ने सरसे स्वाहा नमः शङ्कराय चातुर्मास्यात्मने शुभाय विष्णु वयस्कराय विरूढपदमुद्धात्मने कवचायो नमः शिवाय ज्योतिष्ठोमात्मने नेत्रत्रयाय मौषधो शिवतराय सर्वकृतात्मने अस्त्राय वधो भूद्भवस्वरो मितदिग्बन्धः अस्त्राय भरो भूद्भवस्वरो मितदिग्बन्धः ज्ञानमो ओम आपातालनभस्तलान्तभवन ब्रह्माण्डमाविस्मरज्योतिष्ठाटकलिङ्गमालिवृतपूर्णेन्दुवान्तामृतेः अस्तोकात्मलोकमेकमनुसम्मृद्राणवाकाञ्जपन्नो ध्यायेदेच्छ्रुतभये ध्रुवमनो विप्रोभिनिन्द्रेच्छ्रुन्नो ब्रह्माण्डौ यात्तदेहा भसमयमनुदा भासमाना भुजङ्गले कण्ठे कालाः कवर्ताः कलितसकलाश्चण्डकोदत्तहस्ताः रक्षा रुद्राक्षमाला ममुजश्यामलामूर्तिभेदाः रुद्रा श्रीरुद्रसोक्तप्रकटितविभवा नः प्रयच्छन्तु दौर्क्ष्यम् शक्तिमे मयश्च मे प्रियं च मे नु कामश्च मे सोमरदश्च मे भद्रश्च मे विश्वञ्च मे महच्च मे सप्तञ्च मे ज्ञात्रञ्च मे सोश्च मे प्रदोश्च मे जनञ्च मे लयश्च मा आतञ्च मे व्रतञ्च मे यक्ष्मञ्च मे नामयज्ञ मे धीमातुश्च मे दीर्घायुत्वञ्च मे नवत्रञ्च मे भयञ्च मे सुखञ्च मे सेनञ्च मे सुषाच मे सुदिनञ्च मे ओम शान्ति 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 ओम नो भूः भुवः ईश्वरः निर्माल्यमसृज्या निर्माल्यमसृज्या भवे भवे नैति आद्यं समर्पयामि अति भवे भस्मावित्यर्थं समर्पयामि మీ దగ్గర ఉన్నటువంటి ద్రవ్యాలన్నిటితో చక్కగా అభిషేకం చేస్తున్నది ఓం నమో భగవతే రుద్రాయ ఓం నమో నమస్తే రుద్రవన్యవోదోషవే నమః నమస్తే ధన్మనే బాహుభ్యాం తే నమః యాదేశ్వరమాధుం భవదేశనః శివాదరవ్యాయాదపదేనార్ద్రమణయ ఆదేర్దుజవాదనోరఘోరా పాపకాసనే అయానస్తనమహిందవయాపిహిందాభిజాగదే యామి శంకరచందహాదేవి భరజస్తవే శివాంగిరత్రతాంగ ప్రసన్నగద శివేంద్రదాగ్ర్యాచ్ఛావదామి ధానసర్వజగదస్మగోధపనాశిద అద్భుతదేవ్యాభిజగ హే గురుర్వాణంభయంధ్రవాచేతధాన్యః అదోయస్తామరాజసర్వస్వమంగళః హే దేవగోరుద్రాభుజరిక్షదాదృశవే రాఘవేణే అదోయాసరక్నీలక్వే భవలాహిదః ఉదయనం గోపాలహృదయహార్యః ఉదయనం విశ్వాభూతానదృష్టావరయాదిరః నీలక్రీవాదః ద్రాక్షాయ మీఢే అథోయేసిర్వాణహందేభ్యः నమః ప్రపంచధర్మనస్వమయారార్తన అర్జాన్ యాకదేహత్వపరాధ భగవోప అవదత్తదేశ్వగోధః ద్రాక్షదేవే హేర్యల్యారామఘాద్వానస్సమనాభవ విజంధ్రకపర్జన విజల్యావానవాగోత అనననసేనవావరేదర్శంగిః యాదేహేవేడస్మహస్తే భవదేశనః తయాత్మాం నిస్పదస్వయక్వయాపరిభుజ नमस्ते हस्ताय धायानाय धृष्णवे बाभ्यां नमः बाहुभ्यां धर्मणे परदेशन्मना हेदरस्मानरक्तविस्पदः
अथातहितस्तवारे अस्मन्नथे हितम् नमस्तेस्तु भगवन् श्रीश्वराय देवाय त्रयम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निर्द्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे नान्यधियान्तपतये नमो नमः वृक्षेभ्यो हरिकेशेभ्यः पशूनामपतये नमो नमः सर्पञ्जरायपतये बाभुजाय व्याघ्रेण्णामपतये नमो नमः हरिकेशाय वेद्रेभिष्टानामपतये नमो नमः भवसहेतेजगदाम्बतये नमो नमः रुद्राय क्षेत्राणामपतये नमो नमः सुदायाहञ्जाय वनानामपतये नमो नमः रोहिताय स्तपतये वृक्षाणामपतये वन्दे वारवस्पदाय हृदयनामपतये नमो नमः उच्चैर्घोषाय कर्णयदेवतेनामपतये नमो नमः कृष्णवेदागधावदेशत्वनामपतये नमः नमस्ते भगवान् शङ्करे सेरानामपतये नमो नमः शङ्करे हितमतिदेशकरानामपतये नमो नमः वन्दे परमञ्जये स्थायिनामपतये नमो नमः जरवे प्रजरायारण्यानामपतये नमो नमः श्रीकाभ्यो पतये नमो नमः शिवध्वानतजरध्वप्रकृन्दानामपतये नमो नमः श्रीजने रुद्राय गलिन्दानामपतये नमो नमः शिवध्वानभ्यश्च नमो नमः तन्वानेभ्यः प्रधानेभ्यश्च नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च नमो नमः आदीनेभ्यश्च जनेभ्यश्च नमो नमः सुभद्भ्यो जागर्भ्यश्च नमो नमः तिष्ठद्भ्यो धावद्भ्यश्च नमो नमः सुभाभ्यश्च स्वभावदिभ्यश्च नमो नमः स्वेभ्यो स्वभदिभ्यश्च नमः व्याधिने एभ्यः नमः विरूपेभ्यः स्वरूपेभ्यश्च नमो नमः महद्भ्यः क्षुल्लकेभ्यश्च नमो नमः ऋभ्योर्धेभ्यश्च नमो नमः अर्धेभ्यश्च नमो नमः सेनानिभ्यश्च नमो नमः क्षत्रुभ्यश्च सर्वहेतुभ्यश्च नमः तक्षद्भ्योर्धवारेभ्यश्च नमो नमः कुलालेभ्यः कर्वारे नमो नमः पुण्यष्टेभ्यः निषादेभ्यश्च नमो नमः जगद्भ्यो नगरभ्यश्च नमो नमः रगैभ्यश्च वरेभ्यश्च नमो नमः शब्भ्यश्च वदेभ्यश्च नमः नमो भवाय च रुद्राय च नमः सर्वाय च भूतये च नमो नीलग्रीवाय दिगन्नाय नमः कवर्त्रे च व्यक्तकेशाय नमः सहस्राक्षाय च शतधन्मने च नमः विष्टाय नमो विष्टमाय शेषुपदे च नमः ह्रस्वाय च वामनाय च नमः बृहते च वर्जिते च नमः वृद्धाय च सम्मर्थने च नमः अग्रयाय च प्रथमाय च नमः अश्वेत तेभ्यः नमः उर्व्याय च वत्सन्याय च नमः सुद्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय नमः पौर्वजाय च प्रजाय च नमः मध्यवाय च कल्पाय च नमो च खन्याय च बुद्ध्याय च नमः स्वाभ्याय च प्रतिसर्याय च नमः याम्याय च खेम्याय च नमो वर्याय च खल्याय च मस्लोक्याय च वसान्याय च नमः वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशयनाय च आशीर्धाय नमः शूराय च विन्दते च नमो वर्मणे च परोधने च नमो बिल्मने च कवचरे च नमः स्रोदाय च दुर्दधेनाय च नमो भ्याय च हनन्याय च नमः धृष्टवे च पुरुषाय च नमः दूताय च प्रहिताय च नमः शङ्करे च हिमुदे च नमः स्तेष्टे च वेदाय च नमः स्वागधाय च सुधन्वने च नमः श्रुत्याय च बुद्ध्याय च नमः काट्याय च नेप्याय नमः सूद्याय च रस्याय नमो नाद्याय च वैन्दाय नमः कोप्याय च वत्याय च नमः वृष्याय च वृष्याय च नमो मेघयाय च मत्युत्याय च नमः ईध्रियाय च भव्याय च नमो वाद्याय च रेश्म्याय च नमो वास्तव्याय च वास्तवाय च हरो हर हर नमः सोमाय च रुद्राय च ताम्राय च अरुणाय च नमः शङ्कर भुजपतये नमो उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमः हन्त्रे च हनीयते च नमः वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय भवेत जो भवेत नमः शङ्कराय च वयस्कराय च नमः शिवाय च सुभद्राय नमस्ते अर्धाय च गोल्याय नमः पार्याय च वार्याय च नमः प्रतरणाय च औत्रणाय च नमः आचार्याय च लाद्याय च नमः शिष्याय च वैन्याय च नमः सुगत्याय च प्रवाह्याय च नमः हिरण्याय च प्रमध्याय च नमः गोशिलाय च क्षयनाय च नमः वर्धने च पुलस्त्याय च नमः गोष्ठ्याय च कृष्याय च नमः स्तल्प्याय च गेह्याय नमः काप्याय च गह्वरेष्ठाय च नमः हृदयाय च रेश्म्याय च नमः पागुं सव्याय च रथस्याय च नमः शिष्याय च हरित्याय च नमः लोप्याय च लप्याय च नमः ऊर्व्याय च सूर्म्याय च नमः पर्ण्याय च वर्णहृद्याय च नमः भगुरमानाय च भिद्धते च नमः अक्षते च प्रक्षते च वज्रकेभ्यो हृदेभ्यो नमः खेनकेभ्यो नमः जन्मत्केभ्यो नमः नरहृदेभ्यो नमामि वत्केभ्यः येषां पुरुषाणां येषां पशूनां माभेर्मारोमो येषां किञ्चनाममत् खयद्वीराज प्रभरामहे मतगधान सबसत्यपदे चतुष्पदे विश्वमिष्टं भावे महेश्वरे खयद्वीराय नमः उदे मुदे चन्द्रया शुभराय देवजादश्याम जोर्द्र प्रणीतो माना महान मधुमानार भगवान उक्षत मधुमानो खिलो मानवधे पितरमोत भात्रम प्रिया मानस्तरवोरत्ररेरजः मानस्तोगेदने मानाय समान आगोजमान आस्पेद्रीरजः वीरान मानार्थ भामजावधे विश्वं धर्मसा विधेमते आराते गोघ्नवदपुर जग्ने क्षयद्वीराय सुम्नमस्मेरे अस्तु रक्षा आतिदेव बृहस्पतिः शर्मे चतुर्वरः तहिसदंगत सदैवान मृगन्न भेबवत्र मुक्रम मुरादरित्रेर द्रष्टाना अन्यन्ते अस्मन्वबद्धसेना परगो रुद्रस्य हेतरमनजुरदेशस्य धर्मरघायोः अस्तिरा भगवद्भ्यस्तन समीर्षः दोगान्ने आवड्या मेहिष्ट बृहतम शिवान सुमना भवा परमे वृक्षाय सन्धाय कर्षमसाना
आदरपिनाकं बिभ्रदागहे विकरितबलाहितरमस्ते स्वभायास्ते सहस्रको हेतयान वस्तुनोपन्तदाः तासामीशाना भगवपराधीनामघापरे धाद्रान सत्रियो यर्द्राधुम्यां तेजागो धात्रियो धनेव धन्मार्दनमधे नीलग्रीवाहिलगण्धा सर्वाधः क्षमान्तराः नीलग्रीवाहिलगण्धादिवगोर्द्रावस्दाः ये विक्षेणस्पन्दरा नीलग्रीवाविलासिदाः ये भूतानामधोदयार्धगादर्कवर्तिनः मातरहिवोदादनानो ये प्रधानमधरक्षणलप्रदाय विधाः ये देवस्थान प्रतरन्द दुर्गामन्दोन शङ्कराय एतावन्तश्च भूजावोदत्तयोर्द्रावदस्थरे नमो रुद्रेभ्यो देवपृथिव्यायेऽन्तरिक्षे वातावृषभ्यवस्तेभ्यो दशप्रादे जगदक्षराधिय प्रतीतीर्थयोऽतीतीर्थयोऽर्ध्वास्तेभ्यो नमस्ते न वृणीन्द्रेन्द्रविश्वाविष्णुनाद्वैतम् त्रयम्बकैरामहेतुगन्धं पुष्टवर्धनोर्वारुकवन्धनामृतारुक्षेमामृतादयोर्द्राग्नोयाक्षयोऽधिशयोर्द्राविश्वाभुवना विवेकतस्मै अमृतवे स्वाहा अमृतवे स्वाहा प्राणानागन्धरुद्रमावशान्तकः तेनान्नेनाप्यायुष्वा नमो रुद्राय विष्णवे मृत्युर्मे बाहे सदाशिवो शांति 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 अग्ना विष्णु सदोष देवाबद्धत्वांगिरः द्यम्नेर्वादेभिरागतम् वादिष्टवे प्रथमष्टवे प्रगतिष्टवे प्रसिदिष्टवे धीदिष्टवे कदिष्टवे परष्टवे दोगष्टवे श्रावष्टवे शतष्टवे ज्योतिष्टवे सुष्टवे प्राणस्य मे पानस्य मे ज्ञानस्य मे सुष्टवे तत्संतम आधेदन्य मे वाक्तवे वरष्टवे चक्षुष्टवे त्रत्रन्तवे दक्षस्तवे बलन्तवे दष्टवे दहष्टवे आयुष्टवे धरात्मा आत्मानवे तरोष्टवे धर्मदमे वर्मदवे ज्ञानदवे स्थानदवे परागोहदवे शरीरानदवे ज्येष्ठन्दवे आधिपत्यन्दवे मन्निष्टवे भावष्टवे मष्टवे भष्टवे देवातवे महिमातवे प्रथमातमे वर्षमातमे द्राभयातवे वर्धन्दवे वर्धितवे सत्यन्दवे धृतातवे जगत्तवे धरन्दवे वदस्तवे क्रियस्तवे क्रीडातवे वदस्तवे दातन्दवे निश्चवानन्दवे सुगन्धवे सुगन्धवे विद्वन्दवे वेद्यन्दवे भूतन्दवे भविष्यन्दवे सुगन्धवे सुमधन्दवे अर्थन्दवे अर्थस्तवे क्लुप्तन्दवे क्लिप्तस्तवे वदिष्टवे वदिष्टवे सत्तवे मयस्तवे मयस्तवे प्रियन्दवे मृगावस्तवे गावस्तवे समनवेस्तवे भद्रन्दवे श्रेष्ठवे श्रेष्ठवे देष्टवे भगष्टवे त्रिमनिन्दवे यन्तातवे धर्तातवे क्षेमस्तवे हृदयस्तवे विसर्जमे महच्चमे सप्तमे खात्रचमे सोचमे प्रदोषमे निरन्दवे नयस्तवार्दन्दवे वर्धन्दवे यत्वन्दवे नामयत्ववे जीवादिष्टवे दीर्घायत्वन्दवे नमत्रन्दवे भेन्दवे सुगन्धवे सेनन्दवे दुजादवे सुदिरन्दवे ऊर्चमे सूर्यवाचमे वयश्चमे रथश्चमे घृतचमे मधचमे सख्यचमे नवेदश्चमे कृतश्चमे वृष्णश्चमे जयत्रन्दवे औषधन्दवे रेयस्तवे रायस्तवे पुष्टन्दवे पुष्टिष्टवे प्रभुतवे बहुतवे पूर्णन्दमे पूर्णतरञ्जमे क्षतिश्चमे कोजवाश्चमे नन्दमे क्षुतमे व्रयायचमे यवाचमे माशाचमे तुलाचमे मुद्गाचमे खल्वाचमे गोधूमाचमे प्रेङ्गवश्चमे नवश्चमे श्यामाकाचमे नीलाराचमे अस्माचमे मृत्तिकाचमे गिरयश्चमे पर्वताश्चमे सकलाचमे वनस्पतयश्चमे हेयश्चमे सेजञ्चमे त्रमश्चमे श्यामञ्चमे लोहञ्चमे अग्निश्चमे आपश्चमे वेरुधश्चमे औषधयश्चमे कृष्णवच्चञ्चमे कृष्णवच्चञ्चमे ग्राम्याश्चमे पशवारण्याश्चयज्ञेन कल्पन्तां वित्तन्तवे वित्तिष्टवे भूतन्तवे भूतिष्टवे सुतमे वदतिष्टमे कर्मजवे शक्तिष्टवे अर्धष्टवे एवष्टवे दिष्टवे गतिष्टवे अग्निश्चमे इन्द्रश्चमे पंचाविष्टवे पंचावीतवे त्रिवत्सष्टवे त्रिवत्सातवे यामाच्चमे त्रियोजमे मष्टवाचमे मष्टवैतमक्षाचमे वराजवर्षभस्तवे विहत्तवे नत्वान्तवे धेरिष्टवे आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतां वानो यज्ञेन कल्पतां ज्ञानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां वश्रात्रयज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाक् यज्ञेन कल्पतां आत्मा यज्ञेन कल्पतां यज्ञेन कल्पतां नो एकाचमे तिस्रष्टवे पञ्चदवे सप्तदवे नवदवे एकादशदवे त्रयोदशदवे पञ्चदशदवे सप्तदशदवे नवदशदवे एकविंशतिष्टवे त्रयोविंशतिष्टवे पञ्चविंशतिष्टवे सप्तविंशतिष्टवे नवविंशतिष्टवे एकत्रिंशतिष्टवे त्रयस्त्रिंशतिष्टवे चतुस्रष्टवे अष्टादशवे द्वादशदवे षोडशतमे विंशतिष्टवे चतुर्विंशतिष्टवे अष्टाविंशतिष्टवे द्वात्रिंशतिष्टवे चतुर्विंशतिष्टवे चत्वारिंशतिष्टवे चतुश्चत्वारिंशतिष्टवे अष्टाचत्वारिंशतिष्टवे द्वादश प्रथमश्चापिदश्च कृतश्च दुवष्टवोऽर्थात् सप्तस्त्रियश्च याप्त्यायनस्यान्त्यश्च भूबलश्च भुवनश्चाधिपतिश्च मदानशकोति यद्विश्वे देवास्सोक्तवादः पृथिवीवातर्भावाय गोदेर्बतुमनिष्ये बुधनिष्ये मधवदेन देवेभ्यः वादबुद्ध्यादगोतिश्रेष्ठेन्य मनुष्येभ्यस्तम्मा देवानन्तशोभाये पितरो नो
मदन्तु ओम शांति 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 ओम दक्षिण्यो रावणीमहे गादो यज्ञाय गादो यज्ञपतये देवी स्वस्तिरस्तनः स्वस्तिर्मानसेभ्यः गोर्धन्यगादहे खलु षण्णास्तद्विपदे षण्डदिष्पदे ओम शांति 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 ओम सहस्रदीर्घावृषः सहस्राक्षर सहस्रपाद सभाविं विष्पदा वृत्ता अत्यधिष्ठदशाङ्गुलं एवेदं सर्वं यद्भूतं यच्च भव्यं उदापरतत्त्वशेषाणः यदन्नेनाधिरोहति एतावानस्य महिमा अतोऽध्यायागुश्च पुरुषः आदोऽस्विस्ताभूतानि आदोऽस्विस्ताभूतानि त्रिपादस्यामृतं दिवि त्रिपादोद्बोधयित्पुरुषः दोद्बोधयित्पुरुषः आदोऽस्येह भवात्मनः ततो विश्वन्यग्रामतो शाजनानशने अभि स्मात् विराजदायत विराजोऽधिपुरुषः जातोऽत्यरिच्यत स्याद्भूमिबुधोप्रः यत्पुरुषेण हविजा देवायज्ञपतुन्वत नन्दो अस्यादीराज्यं ग्रीष्म यद्भशरद्भविः सप्तास्यादन्वरथयः वृत्सप्ततमिनः कृताः देवायज्ञं दन्नानाः अबध्नन् पुरुषं पदौ यज्ञं परहेजपौक्षतो पुरुषं जातमकृतः तेन देवाय दन्ता साध्या हृदयश्चये तस्मात् यज्ञात् सर्वोदः अर्धसामादिग्रे छन्दागोंसदिग्रे तस्मादो यजस्तस्मादजायत तस्मादस्माजायन्त एकेतो भयादतः गावोदिग्रे तस्मादो तस्माज्जाता अजावयः यत्पुरुषं यददुः खदिधाव्य कल्पयन् मुखङ्गिमस्तकौ बाहु कावूरो बाधा उच्यते ब्राह्मणस्य मुखमासीत् बाहुराजन्यः कृतः गुरो तदस्यैद्वैस्यः पद्भ्यागं सूत्रो अजायत चन्द्रमामनसो जातः चक्षो सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणात् वायुरजायत नाभ्यासीदन्तरिक्षं शीर्ष्णोद्यौ समवर्तत बुद्ध्यां भूमिर्दशस्तोत्रादो तथा लोकागम् अकल्पयन्नो वेदाहमेनं वृषभान्तम् आदित्यवर्णं तपधत्वपारे सर्वाणि रूपाणि विदध्यधीरः नामानि कृत्वा विवदन्तास्ते धाता पुरस्ताद्यमुदाधार शक्रः प्रविद्वान् प्रतिष्ठदस्रः तमेवं विद्वान् अमृतः भवति नान्यपथाजरायुक्ते यज्ञेन यज्ञमयिदं तदेवाः तान् धर्मान् प्रथवान्यासन् जनागमहिमान् सदन्ते यत्र पूर्वे धाध्याः सन्ति देवाः अद्य सम्भोत पृथिवीर्धाच्च विश्वकर्मणः सुपवर्तदाधि तस्य त्वष्टापृथुद्रोपवेदे तत्पुरुषस्य विश्वपादानमग्रे वेदाहमेदं मृतं महान्तम् आदित्यवर्णं तमधः परस्तात् तमेवं विद्वान् अमृतः भवति नान्यपन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानवहथा उदायते तत्कधीराः परिजानन्ति यम् मरीदेनां पदवेच्छन्द वेधितः यो देवेभ्यः तपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमोर्जाय ब्राह्मणे अर्धं ब्राह्मणजनयन्तः देवाग्रे जतप्रपन्न यस्मैवं ब्राह्मणो विद्यात् अस्य देवा सन्मते वेश्चते लक्ष्मीश्च पद्यौ अहोरात्रे पार्श्वे नक्षत्राणि लोपो अश्विनो याक्तम् विष्णं न जाना अमुं न जाना सर्वं न जाना तच्छय्यो रावणीमहे गादो यज्ञाय गादो यज्ञपतये दैवी स्वस्तिरस्तुनः स्वस्तिर्मानसेभ्यः ऊर्ध्वन्यगादभेहदो सन्नोऽस्तुत्रिपदे चन्द्रदुष्पदे ओम शांति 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 ओम हिरण्यवर्णां हरिणीं सुवर्णरत्नस्मितां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीं रवगानीं यस्यां हिरण्यं इन्द्रिय यज्ञानस्तं वृषाणाम्नो अश्वपूर्वामृतपद्भ्यां हस्तनादप्रबोधिनीं श्रियं देवीं वस्पये श्रीर्मा देवी जगदा काञ्चोस्पदां हिरण्यप्राकारामार्द्राण्डलं दें तृप्तां तर्पयन्ति पत्ने स्थितां मत्वर्णां ताभ्यो भक्वये श्रियौ चन्द्रां प्रभासां यदधातुलं तेन्द्रियं लोके देवदुष्टां तारां तां पत्नीं शरणमहं प्रपद्ये लक्ष्मीर्मेरस्य तां त्वां प्रणये आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽस्मिल्वः तस्य फलानि तपदानन्दवायान्तरायास्तबाह्या लक्ष्मीः उभयतुमान्येव दखकीर्तिश्चमनिनादः प्रादुर्भूताद्विराजतेऽस्मिन् कीर्तिवर्धिं ददातु मे खत्पिपासामलान् ज्येष्ठामलक्ष्मीर्नाशयाम्यः अभूतवदवर्धिं च सर्वान्निर्नतमे गृहात् गन्धद्वारान्तराधर्या नित्यपुष्टाङ्गरेशनी
ఈశ్వరే గోధర్మభూతాళాంతాభయావత్పయే శ్రియం శ్రీర్మే భజతో అక్ష్మీర్మే నశ్వత మనదక్కాముమాగోదవాద సత్తమశీమహే అసూరాగోరపమన్య సమయశ్రే శ్రీదామిషః కర్తవేర ప్రజాభూతా భగదబ్బకర్తవ శ్రియౌ హాదయ మే కులే మాతరం పద్మమాలనీమో ఆపశ్రయం ఆపశ్రయం క్రీడపదమే గృహే నిజదేవేం మాతరం శ్రియం నాభయ మే కులే ఆర్ద్రాం పుష్కరణీం పుష్టిం మింగళాం పద్మమాలినీం చంద్రాం హిరణ్మయీం లక్ష్మీం జాతవేదాం మావహ ఆర్ద్రాయ కర్ణే యష్టిం సువర్ణాం హేమమాలినీం सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः आद्रां यत्करणे यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदां मावः महावः जातवेदा लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वा विद्येयं पुरुषानहमो यश्वतः प्रगतो भूत्वा धुर्यादाद्यमन्महो श्रियः पञ्चदशर्चन्द्रसे कामस्तुतञ्जवेद ॐ महादेव्येत विद्महे विष्णुपत्ये च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ॐ यस्ते मन्यो विधत्वज्रधायकधावोदपुष्टविश्वमाभिषको साह्यामुदासमार्यन्पया युधादहत्कृतेन सह दासहत्कृता मन्युरिन्द्रो मन्युरेवासुदेवो मन्युर्होदावरणो दातवेदाः मन्यं विजयते मानुशीर्याः पायिना मन्यातपदा सुदोषाः अभीः मन्यातपदस्तवी आन्तपदा विदापदहितत्रोनो अमित्रः वृत्रः दस्यः विस्वावधोन्याः भरात्मन्नः संहिमन्याभिभूत्योदास्वयम्भूर्भामो अभिमातिशाहः विस्वदरविस्वरिस्वानत्वास्वोदप्रतनादिभिः भागस्सन्नभपरेदास्पदवक्रत्वादवजस्य प्रदेतः तन्वामन्याकदर्जहेलाहं स्वातनोर्बलदेयाय मेहि अयं ते अस्मि उमेयः कृर्मान् प्रतिदेन सहरे विश्वदायः मन्यो वज्रन्नभिवावोर्स्वहना वजस्सु नर्दमोऽध्यापेः अभिप्रेः दक्षिणतो भवानेधा वृत्राणि लिङ्घना बभूरि जुहोमिते धरणं मध्वाक्रमो वांशप्रथमाभिभाव यजो मन्यो धरणभारिचन्दार्जमानासु त्रिविदामृत्मः ऋग्वेदवायुधांशिषानाभिप्रेयं धनुरो अग्निरूपाः अग्निर्मन्योतु शतसहस्रेणान्येर्न सहरे होदयेधि हत्वा यजत्रानुवदस्ववेदवो दामिमानाविमृथोऽनु तस्मा सहस्रमन्याभिमादमस्मेरजन् मृणन् प्रमृणन् प्रेहितत्रोनु उग्रं देवादो नन्वारुवृद्धे मजीवसं यथा एकदत्तो एको भवनामसुपन्नवे लताभिषं सयिधयेदमुदादे अकर्तर्त्वया गजावयञ्चमन्तङ्घोजं दयाच कुर्महे सकरुद्रयमानवप्रभो अध्वाभवेह पर्यन्तेनामुदहरेवनेमुसविद्वादमुत्सयिता भूता आभूत्यादहदावद्रदाजगदः विवर्षविभूतमुत्तरो कर्तानो मन्योतः वेद्येदवहाधनस्य पुरुषोदसंवृति संवृत्तं धनमभयो द्वाकृतमस्मभ्यो दत्तां मरणश्च मन्युः धर्मनागाधर्मनादिन्देव धर्मनादीव्रासुपदोदयेम धनुष्यत्रोरमकामङ्गना धर्मनाधर्म प्रतिशोदयेम मन्दिराजाय वृत्तहे तावदपुत्राय धीमहि तन्नो मन्यप्रचोदयात् आञ्जनेयाय वृत्तहे वाजपुत्राय धीमहि तन्नो हनुमत्प्रचोदयात् ॐ शान्ति शान्ति शान्तिः ॐ अधः हंपुलो सगाనికి చాలు ओम अधपुरुषो हवै नारायणो कामयत प्रजासृजयति नारायणात्प्राणो दायते मनस्सर्वेन्द्रियामिता खं वायुर्ज्योतिराप पृथिवी विश्वस्य धारिणी नारायणात् ब्रह्मा दायते नारायणाद्रुद्रो दायते नारायणादिन्द्रो दायते नारायणात् प्रजापतयः प्रजायन्ते नारायणात् द्वादशादित्या रुद्रावतवः सर्वान् प्रचण्डागुंसि नारायणादेव सपत्पद्यन्ते नारायणे प्रवर्तन्ते नारायणे प्रलीयन्ते ओम अथ नित्यो नारायणः ब्रह्मा नारायणः शिवश्च नारायणः चक्रश्च नारायणः यावा पृथिव्यो च नारायणः कालश्च नारायणः विधश्च नारायणः ऊर्ध्वश्च नारायणः अधश्च नारायणः अंतर्बहिश्च नारायणः नारायण एव सर्वो यद्भूतो यच्च भव्यं निष्कलो निरञ्जनो निर्विकल्पो निराख्यातशुद्धो देव एको नारायणः न द्वितीयोऽस्ति कश्चित् य एवं वेद स विष्णुरेव भवति स विष्णुरेव भवति ओमित्यग्रे व्याहरेत् नमयति पश्चात् नारायणायेत्युपरिष्टात् ओमित्येकाक्षरो नमयति द्वे अक्षरे
नारायणायेति पञ्चाक्षराणि एतद्वै नारायणस्याष्टाक्षरं पदो यो ह वै नारायणस्याष्टाक्षरं पदमध्येति अनुभवः सर्वमायुरेति इन्दते प्राणामत्यगुणायस्मोदङ्गोपत्यो ततो मृतत्वमुष्णुते ततो मृतत्वमुष्णुत इति य एवं वेद प्रत्यगानन्दं ब्रह्मपुरुषं प्रणवस्वरूपो अकार उकार नकार इति तानेकधातमभरत्तदेकतोमिति यमुक्त्वा मुच्यते योगी जन्मसंसारबन्धनादो ओं नमो नारायणायेति मन्त्रोपासकः वैकुण्ठभुवनलोकङ्गविश्वति तदिदं वरं पुण्डरीकं विघ्नानघनमो तस्मात् तदिदात्मात्रो ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्यो मददोदनो सर्वभूतस्थमेकं नारायणो कारणरूपमकारपरब्रह्मो एतद्धर्मजो योधीते प्रातरधेयानो रात्रिकृतं भावं नाशकति सायमधेयानो दिवसकृतं भावं नाशकति माभ्यं दिनमादित्याभिमुखो धियानः पञ्चपादकोपपादकात्प्रमुच्यते वेदपारायण पुण्यं लभते नारायण सायुज्यमवाप्नोति नारायण सायुज्यमवाप्नोति य एवं वेद इत्युपनिषदो सहना भवतो सहनो भुनक्तो सह वीर्यं करवावहै तेजस्विनामधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 मित्रोऽसि वरुणोऽसि समहं विश्वैर्देवैः क्षत्रस्य नाभिरति क्षत्रस्य योनिरति स्यो नामासीद सुषदामासीद मात्माहि कुंसीतो मामाहि कुंसीतो निषदानध्रुवव्रतोवर्णः अस्यास्त्वा साम्राज्याय सुक्रतुः देवस्य त्वादविदुः प्रथमे अश्विनोर्बाहुभ्याम् ऊष्महस्ताभ्याम् वैशत्येन वेदसे ब्रह्मवर्चसाभिगञ्जामि देवस्य त्वादविदुः प्रथमे अश्विनोर्बाहुभ्याम् ऊष्महस्ताभ्याम् सरस्वत्यै भैषत्येन वीर्यायान्नाद्यायाभिगञ्जामि देवस्य त्वादविदुः प्रथमे अश्विनोर्बाहुभ्याम् ऊष्महस्ताभ्याम् इन्द्रस्येन्द्रियेण श्रिययसदे परायाभिगञ्जामि अर्यमनं बृहस्पतिमिन्द्रं दानाय चोदया वाचं विष्णुनो जलस्पते गोदविदामञ्चमादिनो सोमगो राजानं वरुणमग्निमन्वारभामहे आदित्यान् विष्णुनो सूर्यं ब्रह्माणं च बृहस्पतिं देवस्य त्वादविदुः प्रथमे अश्विनोर्बाहुभ्याम् ऊष्महस्ताभ्याम् सरस्वत्यै वाचो यन्त्रेणाग्ने स्वासाम्राज्येनाभिगञ्जामीन्द्रस्य बृहस्पते स्वासाम्राज्येन अभिगञ्जामि देवास्तेन्द्रं ज्येष्ठावरुणराजानाधस्ता स्वपरिष्टाच्छमान्तरवा एतेन पूतानवेद्यो न प्रोक्षितो यतेन नतः प्राचीनं प्रोक्षति यत्सिञ्चनमाद्येन प्रोक्षति तेन पूतस्तेन मेध्यस्तेन प्रोक्षितः वसमस्त्वा पुरस्तादभिगञ्जन्तो गायत्रेण छन्दसा रुद्रास्त्वा दक्षिणतोऽभिगञ्जन्तु त्रैष्टभेन छन्दसा आदित्यास्त्वा पश्चादभिगञ्जन्तु जागतेन छन्दसा विश्वे त्वा देवावुत्तरतोऽभिगञ्जत्वा विष्णुभेन छन्दसा बृहस्पतिस्तोपरिष्टादभिगञ्जतमाङ्केन छन्दसा दिवा रुद्राजस्थिरधन्मने गिरः क्षिप्रेषते देवाय स्वधाम्ने अषाढाय सहमानाय मेघे दिग्मायुधाय भरदासुरादरा वादत्तेभे रुद्रजन्तमेभिः शतजो हिमा असय्यभेषदेभिः यस्मद्वेदो वितरं यगुहः यमीमाजुश्चादयस्माविशूदिः अर्हन् विभर्षिमानस्तोके आते पितर्मरुदागुम्नवेदो मानः सूर्यस्य चन्द्रजोऽव्योधाः अभिनो वेदो अर्वदिक्षवेद प्रजाये महि रुद्रप्रजाभिः एवावभ्रो व्रजपदे किदानाम् यथा देवनहर्णेशेन हगुसि आवनस्रोर्लोरुद्रेह बोधि बृहत्पदेव विदधे स्वीनाः हरिणो रत्नस्य हेतिस्पहिस्पदो मेढुष्टमारहत् विभर्ति तमग्ने रुद्र आवोधागानो
तवस्तहेयद्विदुष्यधर्वाजा विश्वस्यक्षयति भेषदस्य यक्ष्मा महेनो नमो भिर्देववदनस्व अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वदेशदोयो शिवाभिवर्षणः एते सहस्रमयदब्बाधा वृत्यो वृत्यायं तवे तां यज्ञस्य मायया सर्वान् वेदामहे वृत्यावे स्वाहा वृत्यावे स्वाहा प्राणारः किरन्धैर्रुद्रोमाविधान्तकः तेनान्येनाप्यायस्व नमो रुद्राय विष्णवे वृत्तिर्वे पाहि सदाशिवो ॐ शान्ति शान्ति शान्तिः ओम शिवाय नमः महेश्वराय नमः शंभवे नमः विनायकाय नमः सुदेघराय नमः वामदेवाय नमः विरूपाक्षाय नमः करुणाय नमः निरोधाय नमः देवाय नमः सोलमनः खट्वांग नमः विष्णुवल्लभाय नमः अर्भक नमः हरेर्दल कवरं पंचु खट्वांग नमः विष्णुवल्लभाय नमः श्रेष्ठविष्णात्मिका नादात्मिका भक्तवत्सलभाय नमः सर्वाय नमः त्रिलोके महाजितकन्नाय नमः देवाय नमः कृपालने नमः कामरने नमः अंधकार नमः गंगाधर नमः दलाराक्ष नमः कालकल नमः कृपान नमः भीमनाम नमः मृगवन नमः जनार्दन नमः कैलासवद नमः कवद नमः कठोर नमः कृतांतिक नमः वृषांग नमः वृषभारूढ़ नमः भस्मोद्धर नमः सौप्रिय नमः सर्वमयाग नमः त्रये मूर्ते नमः निस्मरण सर्वज्ञ नमः सोमसूर्याग नमः विजयमय नमः सोमः नमः अंतवक्त्राय नमः सदाशिवाय नमः विश्वेश्वराय नमः वीरभद्राय नमः गणनाथ नमः प्रजापते नमः हिरण्यर्थ नमः दुर्दर्शन नमः गिरीश नमः गिरीशाय नमः नगाय नमः भुजंगभूषण नमः भर्गा नमः गिरिधर नमः गिरीश नमः गिरिवद नमः पुरारथ नमः भगवान नमः प्रदादेव नमः मृत्युंजयाय नमः सूक्ष्मतम नमः जगद्व्याप नमः जगद्गुरु नमः व्योमकेश नमः महासेन जनक नमः चार विक्रम नमः रुद्राय नमः भूतपद नमः स्थानवे नमः अहिर्भुजनादिकं नमः त्रिमूर्ति नमः तात्विक नमः शुद्ध विग्रह शाश्वत नमः कन्नपद नमः नमः पादमुखि नमः प्रदाय नमः पुत्र नमः देवाय नमः महादेवाय नमः जय नमः हरि नमः पोषण नमः एक नमः रक्षात् भर हर नमः हर नमः भगरे त्रिविक्रम एक नमः धात्राक्ष नमः धात्रवद नमः भवर्ग नमः धारकाय नमः परमेश्वराय नमः ओम भवाय देवाय नमः सर्वाय देवाय नमः ईशानाय देवाय नमः वसुदेव देवाय नमः रुद्राय देवाय नमः उग्राय देवाय नमः भीमाय देवाय नमः भावे देवाय नमः भवस्य देवस्य नमः शर्वस्य देवस्य नमः ईशानस्य देवस्य नमः वसुदेव देवस्य नमः रुद्रस्य देवस्य नमः उग्रस्य देवस्य नमः भीमस्य देवस्य नमः महतो देवस्य वद्यै नमः महतो ఎడమ చేతిలో పెట్టుకోకూడదు అందుకని చెప్పించింది महतो देवस्य पत्यै नमः चालाने उन्हेगा महतो देवस्य पत्यै नमः ओम भद्रकाल्ये नमः ओम कामरूपाय नमः महाविद्याय नमः यशस्विन्ये नमः महाश्रयाय नमः महाभागाय नमः ओम दक्षयागाभिभेदिन्ये नमः रुद्रकोपः समुद्भूत नमः भद्राय नमः मुद्राय नमः ओम शिवङ्कर्ये नमः ओम चन्द्रिकाय नमः चन्द्रवदनाय नमः रोचनाक्षः शोभिन्ये नमः ओम इन्द्रादिकमन्ये नमः ओम शान्ताय नमः चन्द्रलेखाविभूषणाय नमः भक्तार्त्यहारण्ये नमः मुक्ताय नमः चण्डिकानन्ददायिन्ये नमः ओम सौदानिन्ये नमः ओम सुधामूर्ति दुर्गालंकार भूषिताय नमः सुभाधन्ये नमः ओम सुनासाय नमः ओम त्रिकालज्ञाय नमः दुरंधराय नमः सर्वज्ञाय नमः सर्वलोकेस्य नमः ओम देवयोनये नमः ओम अयोनिजाय नमः ओम निर्गुणाय नमः ओम निरहंकाराय नमः ओम लोककल्याणकारिण्ये नमः सर्वलोकप्रियाय नमः ओम गौर्ये नमः ओम सर्वकार्यविवर्धिन्ये नमः ओम तेजोपत्ये नमः ओम महामात्रे नमः ओम कोटिसूर्य समप्रभाय नमः ओम वीरभद्राकृतानन्दभोगिन्ये नमः वीरसेविताय नमः ओम नारदादि मुनिस्तुत्याय नमः ओम नित्याय नमः ओम सत्याय नमः ओम तपस्विन्ये नमः ओम ज्ञानरूपाय नमः ओम कलातीताय नमः ओम भक्ताभीष्टप्रदाय नमः ओम कैलासनवय नमः ओम शुभराय नमः ओम क्षमाय नमः ओम श्रिये नमः ओम सर्वमङ्गलाय नमः ओम सिद्धविद्याय नमः ओम महासिद्ध्यै नमः ओम कामिन्ये नमः ओम पद्मलोचनाय नमः ओम देवप्रियाय नमः ओम दैत्यहन्त्रे नमः ओम दक्षगर्भापहारिण्ये नमः शिवशासनकर्त्रे नमः ओम शैवानन्दाविधायिन्ये नमः ओम भवभाजा देहन्त्रे नमः समनांग शुकारिण्ये नमः ओम लपोदर्ये नमः महाकाल्ये नमः भेषणास्याय नमः सुरेश्वर्ये नमः महानिद्राय नमः ओम योगनिद्राय नमः प्रज्ञाय नमः वार्ताय नमः क्रियावत्ये नमः पुत्र पौत्रप्रदाय नमः साध्यै नमः ओम सेनायुद्धा सुकाङ्क्षिण्ये नमः शम्भवे इच्छाय नमः कृपासिद्धवे नमः चिण्ये नमः चण्डपराक्रमाय नमः शोभाय नमः भगवत्ये नमः राजाय नमः दुर्गाय नमः नीलाय नमः मनोगत्ये नमः खेदर्ये नमः खड्गिन्ये नमः चक्रहस्ताय नमः ओम शूलविधारिण्ये नमः शोभानाय नमः चक्रहस्ताय नमः पादसंचारिण्ये नमः पराय नमः तपस्सिद्धिप्रदाय नमः देव्यै नमः देवरभद्रा सहायिन्ये नमः धन्धान्यकर्ये नमः विश्वाय नमः मनोमालिन्यहारिण्ये नमः सुनक्षत्रोद्भवकार्ये नमः वंशवृद्धिप्रदाय नमः ब्रह्मादि स्वरसंसेव्याय नमः शाङ्कर्ये नमः प्रियभाजन्ये
भूतं प्रेत विसाचादि आरण्यमो समन्विस्वन्यमहाभूतो पुण्यक्षेत्रकृतावासादिमो प्रत्यक्ष परमेश्वरिमो श्री भद्रकाल्ये महा रत्न नानाविध परिमल पत्र पुष्प अक्षर पूजां समर्पयामि धूपाघरापयामि धूपाघरापयामि धूपं वनस्पतिर्भवेर्दिभिर्नानागन्धैः सदंयतः आघ्रे सर्वदेवानां धूपोऽयं वर्तिगुरुस्केदानो बलाजनः धूपाघरापयामि फलप्रवधनाय नमः दीपं दर्शयामि धूपदीपानन्तरं धानमयं समर्पयामि सर्वभूतकमलाय नमः नैवेद्यं भगवो देवशनिर्महाप्रचोदयादो सत्यं वर्ते न प्रभञ्जामि अमृतमस्तु अमृतो वर्तते साङ्गसपरिवारमिन्द्रि भवानि चक्रस्वामिने नमः यथा भागं नारिकेल सकलान् निवेदयामि अद्रसमुद्रफलान् निवेदयामि ॐ नमः स्वाहा ॐ अपानाय स्वाहा ॐ ध्यानाय स्वाहा ॐ प्रधानाय स्वाहा ॐ समानाय स्वाहा मध्ये मध्ये पानीयं समर्पयामि प्रावजनं समर्पयामि हस्तौ विक्षयामि पादौ विक्षयामि तथा आचमनीयं समर्पयामि ताम्बूलं भोगे फलस्करपरे ध्यानवल्लेदिनो भुक्ता चूर्णतमायुक्तं ताम्बूलं गतिगुरुजलां नो ताम्बूलं समर्पयामि ताम्बूलदानानन्तरं गन्धुषं समर्पयामि नीराजनं दर्शयामि घोरघोरेभ्यो घोरघोरदरेभ्यः सर्वेभ्यो नमस्ते रुद्ररूपेभ्यः उमाकान्ताय कान्ताय कामिनार्थप्रदायिने श्रीगिरीशाय देवाय मल्लिनाथाय मङ्गलम् आनन्दगिरिपुरनिराजनन्दयामि नीराजनं भेद्धा आचमनीयं समर्पयामि हर पार्वतीप्रिये हर हर महादेव हर तत्पुरुषाय हे महादेवाय तन्नो रुद्रः प्रचोदयात् सुब्रह्मण्य मंत्रपुष्पाञ्जलिं समर्पयामि ईशानस्रवविद्यानां ईश्वरस्रवभूतानां आत्मप्रदक्षिण नमस्कारं समर्पयामि ओं भवाय देवाय नमः शर्वाय देवाय नमः ईशानाय देवाय नमः वसुदेवाय नमः रुद्राय देवाय नमः रुद्राय देवाय नमः भीमाय देवाय नमः महादेवाय देवाय नमः भवस्य देवस्य पतिमः सर्वस्य देवस्य नमः ईशानस्य देवस्य नमः रुद्राय देवस्य नमः रुद्रस्य देवस्य नमः उग्रस्य देवस्य पतिमः भीमस्य देवस्य नमः महादेव देवस्य नमः भवन् देवं समर्पयामि ఇందాట్లాగనే తర్పణ చేస్తున్నండి చేతిలో నీరు వేసుకుంటారు అది చేస్తున్నండి నీరు వేసుకుంటారు నన్ను చేయండి भवन देवंद्रपयामि शरवदेवंद्रपयामि ईशानदेवंद्रपयामि वसुदेवंद्रपयामि रुद्रदेवंद्रपयामि उग्रदेवंद्रपयामि भेमदेवंद्रपयामि महादेवंद्रपयामि भवस्य देवस्वदेवंद्रपयामि सर्वस्य देवस्वदेवंद्रपयामि ईशानस्य देवस्वदेवंद्रपयामि देवस्वदेवंद्रपयामि रुद्रस्य देवस्वदेवंद्रपयामि उग्रस्य देवस्वदेवंद्रपयामि देवस्य देवस्वदेवंद्रपयामि महतो देवस्वदेवंद्रपयामि तत्पुरुषाय रुद्रगायत्रीञ्जवे तत्पुरुषाय महादेव तत्पुरुषाय हे महादेवाय हे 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 तत्पुरुषाय सहिता सकृतो रुद्रवाराभिषेकेन भगवान् सर्वात्मकः श्री सांगसपरिवारेण श्री भवानी शंकर स्वामी देवतार्पणमस्तु एतद्फलं परमेश्वरार्पणमस्तु एतद्फलं परमेश्वरार्पणमस्तु।